Namo, Narayana. Anugrah the 10th Amendment has the 10th Amendment 1000, for reciting 10,000 their respective aliens. Text and audio. But the missing the 10th aliens. श्रीशैलेशयावात्रम् देवक्यादिगुणार्णवम् यदीन्द्रप्रभम् वन्देरम् यजामादरम् मुने लक्ष्मीनारसमारम्भाम् नारयावनमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम् यो नित्यमत्युपराम्बुजयुग्मयुग्म व्यामोहदस्तदिगणानि गणाय मेने अस्मद्गुरोर्भगवतोऽसुनैकसिन्धोः रामानुजस्य चरणौ शरणम् प्रपद्ये माता पिता युवतयस्तनया युवोये सर्वम् यदेव नियमेन वदन्तयानाम् आद्यस्य न कुलवैर्वराविरामम् श्रीमत्तदङ्गीहरम् प्रणमामि बोद्धा बोधम् धनस्य महदाक्वयभट्टनाथ श्रीभक्तिधारकुलशेखर योगिवाहान् भक्ताङ्गदेन परहार यतीन्द्रविश्वान् श्रीमद्भराङ्गुधमयिम् प्रणतोऽस्मि नित्यम् रामानुजयापात्रम् ज्ञानवैराग्यभूषणम् श्रीमद्वेङ्कटनाथार्यम् वन्दे वेदान्तदेशिकम् लक्ष्मीनाथसमारम्भाम् नादयावनमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम् यो नित्यमच्युतपदाम्बुजयुग्मयुग्म व्यामोहदस्तविधानि गणाय मेने अस्मद्गुरोर्भगवतोऽस्मदैकसिन्धोः रामानुजस्य चरणौ चरणम् प्रपद्ये माता पिता युवतयस्तनया युवोदे सर्वम् यदेव नियमेन वदन्तयानाम् आद्यस्य न कुलपतेर्भवराविरामम् श्रीमद्तदङ्गीहरम् प्रणमामि बोद्धा बोधम् धनस्य महदाक्वयभट्टनाथ श्रीभक्तिधारकुलशेखर योगिवाहान् भक्ताङ्गदेन परहार यतीन्द्रविश्वान् श्रीमत्पराङ्गुधमयिम् प्रणतोऽस्मि नित्यम्